सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। षष्ठः श्लोकः। रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घः सम्पूर्यमाण भुवनत्रय भीतचेताः मा प्रजाः सृज तपश्चर मङ्गलायेत्याचष्टतं कमलभूर्भवदीरितात्मा। पदच्छेदः। रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घः सम्पूर्यमाण भुवनत्रय भीतचेताः मा प्रजाः सृज तपः चर मंगलाय इति आचष्ट तं कमलभूः भवदीरितात्मा। अन्वयः। रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घः सम्पूर्यमाण भुवनत्रय भीतचेताः कमलभूः भवदीरितात्मा सन् त्वं प्रजाः मा सृज मंगलाय तपः चर इति तम् आचष्ट। रुद्रस्य प्रजासृष्टिं वर्णयति। कमलभूः ब्रह्मदेवः किं विधः कमलभूः? रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घः सम्पूर्यमाण भुवनत्रय भीतचेताः कमलभूः। रुद्रेण अभिसृष्टः भयदा आकृतिः येषां ते तथा भूतैः भयद आकृतिभिः भयङ्करस्वरूपैः रुद्राणां सङ्घैः सम्पूर्यमाणं यत् भुवनानां त्रयं तस्मात् भीतं भयाक्रान्तं चेतः मानसं यस्य सः। रुद्रेण ब्रह्माज्ञामनुसृत्य स्वस्त्रीषु उत्पादितैः भयङ्करस्वरूपैः रुद्राणां समूहैः लोकत्रयं सम्यक् सर्वत्र व्याप्यमानम् इति विज्ञाय भीतमानसः सन् कमलभूः भयदा वृषभारूढा भस्माङ्गरागा धृतघट्वाङ्ग परशु हरिणकपालचर्मवसना फणिपतिभूषणा वह्निनयना आकृतिः यस्य तादृशेन रुद्रसङ्घेन सम्पूर्यमाणं यत् भुवनत्रयं तस्मात् भीतचेताः कमलभूः। रुद्रेण सृष्टैः भयङ्कररूपिभिः रुद्रगणैः लोकत्रयं सम्पूर्यमाणं दृष्ट्वा भीतः ब्रह्मा भवदीरितात्मा भवता ईरितः आत्मा मनः यस्य सः। भगवता श्रीहरिणा प्रेरितः प्रचोदितः भगवान् अंतर्यामी रूपेण स्थित्वा अस्मान् सर्वान् प्रेरयति। आचार्याः वदन्ति न देवा दण्डमादाय रक्षन्ति पशुपालवत् यं तु रक्षितुमिच्छन्ति सद्बुद्ध्या योजयन्ति तम् इति। अग्रे ब्रह्मणः वचनमस्ति। त्वं प्रजाः मा सृज मंगलाय तपः चर इति तम् आचष्ट। त्वं रुद्रः प्रजाः मा सृज। निषेधार्थकः मा शब्दः अव्ययम्। संभ्रमातिरेक द्योतनाय द्युरुक्तिः मा इति। मा सृज प्रजानां सृष्ट्या अलम् इत्यर्थः। सृज विसर्गे इत्यस्मात् विधौ लोट्लकारे परस्मैपदे मध्यमपुरुष एकवचनम्। त्वं प्रजासृष्टिम् इतः परं मा कुरु इति। मा ईदृशीः प्रजाः सृज। भागवते किम् उच्यते? अलं प्रजाभिः सृष्टाभिरीदृशीभिः सुरोत्तम मया सह दहन्तीभिर्दिशः चक्षुर्भिरुल्बणैः। उल्बणैः चक्षुर्भिः दिशः मया सह दहन्तीभिः प्रजाभिः अलम् इति। अन्यथा किं करणीयम्? मंगलाय तपः चर। मंगलं शुभं प्राप्तुं लोककल्याणाय सर्वलोकसुखाय तपः चर तपः आचर।
चरुधातोः विधौ लोट्लकारे परस्मैपदे मध्यमपुरुष एकवचनम् इति तम् आचष्ट इति तं रुद्रम् आचष्ट कमलभूः आख्यातवान् आङ्पूर्वकात् चक्षिन् लङ्लकारे आत्मनेपदे प्रथमपुरुष एकवचनम् आचष्ट। भागवतस्य श्लोकान् एवमेव पठामि। रुद्राणां रुद्रसृष्टानां समन्तात् ग्रसतां जगत् निशाम्यासङ्ख्यशो यूथान् प्रजापतिरशङ्कत अलं प्रजाभिः सृष्टाभिरीदृशेभिः सुरोत्तम मया सह दहन्तीभिर्दिशः चक्षुर्भिरुल्बणैः तप आतिष्ठ भद्रं ते सर्वभूतसुखावहं तपसैव यथा पूर्वं स्रष्टा विश्वमिदं भवान् तपसैव परं ज्योतिर्भगवन्तमधोक्षजं सर्वभूतगुहावासमञ्जसा विन्दते पुमान्। मैत्रेय उवाच एवमात्मभुवादिष्टः परिक्रम्य गिरां पतिं बाढमित्यमुमामन्त्र्य विवेश तपसे वनम्। चिन्तनं विना प्रवृत्तिः अनर्थकारणं भवेत्। तस्य निवारणार्थं लोकसुखाय च तपः एव उपायः इति सूचयति। ब्रह्माज्ञामनुसृत्य रुद्रेण सृष्टैः भयदाकृतिभिः रुद्रसङ्घैः लोकत्रयं सम्पूर्यमाणं दृष्ट्वा भीतः ब्रह्मा भगवता विष्णुना प्रेरितः सन् प्रजानां सृष्ट्या अलं शुभप्राप्त्यै तपश्चर इति तं रुद्रम् आदिदेश। रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घः सम्पूर्यमाण भुवनत्रय भीतचेताः मा प्रजाः सृज तपश्चर मङ्गलायैत्याचष्टतं कमलभूर्भवदीरितात्मा। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।